कैलासशिखरे रम्ये मुक्ता माणिक्यमण्डपे। रत्नसिंहासनासीनं प्रमत्तैः परिवारितम्। भर्तारं सर्वधर्मज्ञं पार्वती परमेश्वरम्। बद्धाञ्जलिपुटा भूत्वा पप्रच्छ विनयान्विता। पार्वती उवाच यत्त्वयोक्तं जगन्नाथः सुभृशं क्षेममिच्छताम्। सौदर्शनमृते शास्त्रं नास्ति चान्यदिति प्रभो। तत्र काचिद्विवक्षास्ति तमर्थं प्रतिमे प्रभो। एवमुक्तस्त्वहिर्बुध्न्यः पार्वतीं प्रत्युवाच ताम्। अहिर्बुध्न्य।